महागणाधिपति देवताक्षरान् भवतः श्रीराम प्रोचितात् भवतः हनुमानस्तते भवतदेवेभ्यो नमस्तमः अगन्धसर्भाक्षरेदबलोद्भवतः श्रीरामचतुर्भुजोक्षरद्भवतदेवेभ्यो नमस्तमः हनुमदेवगमन् विश्वश्रतात्मनान्वितान् भवतः सदाङ्गमङ्गलप्रभयोजपते भवतः श्रीरामचतुर्भुजोक्षरद्भवतदेवेभ्यो नमस्तमः स्वामिन्वत्पुष्पार्चकरात् भवतदेवेभ्यो नमस्तमः सिन्धूरश्रीरामचतुर्भुजोक्षरद्भवतदेवेभ्यो नमस्तमः स्वामिन्वादिवद्भाक्षरान् भवतः अक्षरप्रभये चतुर्भुजोद्भवतः सिन्धूरलोलिकप्रिया व्यासद्भवतदेवेभ्यो नमस्तमः हनुमानस्तते भवतदेवेभ्यो नमस्तमः देवान् भवतः सिन्धूरश्रीरामचते भवतः सकलप्रियप्रबोधः भवतः हनुमानस्ततात् भवतः अजन्तस्तम्भशिरे भवतदेवेभ्यो नमस्तमः श्री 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 तूर्पुविराजने स्वामी महादेवसन्निधे भवतः आदस्तमत्योदवदेवभवतः अक्षतपुष्पमाल्यात् भवतदेवेभ्यो नमस्तमः नानाविधपरिमलमन्तपुष्पेर्चकरो भवतदेवेभ्यो नमस्तमः अगन्धसम्भाक्षरा